वराहपुराणं त्रयश्चत्वारिंशदधिकशततमोऽध्यायः। अथ मन्दारमहिमनिरूपणम्। मन्दारतीर्थमाहात्म्यम्। तत्र प्रापणो नाम गिरिः, स्नानकुण्डं नाम तीर्थम्, मोदनं नाम तीर्थम्, वैकुण्ठकारणं नाम तीर्थम्, सोमस्रोतो नाम तीर्थम्, पूर्वेण गुह्य नाम तीर्थम्, विन्ध्यविनिसृतं गुह्यं तीर्थम्, पश्चिमपार्श्वे देवसमन्वितं चक्रवर्तं नाम तीर्थम्, गुह्यो गभीरको नाम महाह्रदः, दक्षिणे चक्रं वामे गदा एतच्छ्रवणफलम्। श्रीवराह उवाच पुनरन्यत् प्रवक्ष्यामि, एकान्तं शृणु सुन्दरी, स्थानं मे परमं गुह्यं मद्भक्तानां सुखावहम्। जाह्नव्या दक्षिणे कूले विन्ध्यपृष्ठसमाश्रितम्, मन्दारेति च विख्यातं सर्वभागवतप्रियम्। तत्र त्रेतायुगे भूमे रामो नाम महाद्युतिः, भविष्यति न सन्देहः स च मां स्थापयिष्यति। नारायणमुखाच्छ्रुत्वा धर्मकामा वसुन्धरा, उवाच मधुरं वाक्यं लोकनाथं जनार्दनम्। धरण्युवाच देवदेव महादेव हरे नारायण प्रभो, मन्दारेति त्वया प्रोक्तं देवधर्मार्थ संयुतम्। मन्दारे कानि कर्माणि कुर्वन्ति च ततो नराः, कांश्च लोकान् प्रपद्यन्ते तत्र कर्म कृतो नराः। मन्दारे कानि गुह्यानि रहस्यं किं च तत्र वै, वक्तुमर्हस्य शेषेण परं कौतूहलं मम। श्रीवराह उवाच शृणु सुन्दरी यत्नेन यन्मां त्वं परिपृच्छसि, कथयिष्यामि ते गुह्यां मन्दारस्य महाक्रियां। क्रीडमानोऽस्महं तत्र मन्दारे पुष्पिते तदा, मन्दारपुष्पमादाय मनोज्ञं न्यस्य वै हृदि। ततो ममाभवच्चिन्ता मन्दारे पर्वतस्थिते, तत्रैकादश कुण्डानि विस्तृतानि गिरौधरे। विन्ध्ये च मत्प्रभावेण मन्दारश्च महाद्रुमः, स्थितोऽहं तत्र सुभगे भक्तानुग्रहकाम्यया। दर्शनीयतमं स्थानं मनोज्ञं यच्छिलातलं, यत्र तिष्ठाम्यहं देवी मन्दारद्रुममाश्रितः। विस्मयं शृणु सुश्रोणे
मन्दारेऽस्मिन् महाद्रुमे द्वादश्यां च चतुर्दश्यां स पुष्पते महाद्रुमः तत्र मध्याह्नवेलायां वीक्ष्यमाणो जनैस्ततः ततोऽन्यदीनमासाद्य दृश्यते न कदाचन तस्मिन् मन्दारकुण्डे तु एकभक्तोषितो नरः स्नानं करोति शुद्धात्मा स गच्छेत् परमां गतिम् अथ प्राणान् प्रमुच्येत कुण्डे मन्दार संस्थिते तपः कृत्वा वरारोहे मम लोकं स गच्छति तस्य चोत्तरपार्श्वे च प्रापणं नाम वै गिरिः तिस्रो धारा पतन्त्यत्र दक्षिणां दिशमाश्रिताः स्नानकुण्डमिति ख्यातं तस्मिन् क्षेत्रे परं मम दक्षिणे पतते धारा स्रवते चोत्तरामुखम् तत्र स्नातो वरारोहे एकरात्रोषितो नरः मोदनं दक्षिणे शृङ्गे तस्मिन् मेरोशिलोच्चये तत्राथ मुञ्चते प्राणान् मम कर्म परायणः सर्वसङ्गं परित्यज्य मम लोकं स गच्छति तस्य पूर्वोत्तरे पार्श्वे गुह्यं वैकुण्ठकारणम् यत्र धारा पतत्येका हरिद्रावर्णसन्निभा यस्तत्र कुरुते स्नानम् ऐकरात्रोषितो नरः नाकपृष्ठं समासाद्य मोदते सह दैवतैः तथात्र मुञ्चते प्राणान् कृतकृत्यः सुनिश्चितः तारयित्वा कुलं सर्वं मम लोकं प्रपद्यते तस्य दक्षिणपूर्वेण समस्रोतो वराङ्गणे पतते विन्ध्यशृङ्गेषु अगाधश्च महाद्रदः पतते विन्ध्यशृङ्गेषु अगाधश्च महाह्रदः तत्र स्नानं तु कुर्वीत एकभक्तोषितो नरः मोदते पूर्वपार्श्वे तु तस्मिन् मेरोशिलोच्चये अथात्र मुञ्चते प्राणान् मम चित्तव्यवस्थितः चित्वा वै सर्वसंसारं मम लोकं स गच्छति मन्दारस्य तु पूर्वेण गुह्यं कोठर संस्थितम् यत्र धारा पतत्येका मुसलाकृतिका शुभा तत्र स्नानं प्रकुर्वीत पञ्चभक्तोषितो नरः मोदते पूर्वपार्श्वे च मेरो तस्मिन् चिलोच्चये अथात्र मुञ्चते प्राणान् कृत्वा कर्म सुदुष्करम् मेरुशृङ्गं समुत्सृज्य मम लोकं च गच्छति तस्य दक्षिणपार्श्वे तु गुह्यं विन्ध्यविनिसृतम् पञ्चधारा पतन्त्यत्र
मुसलाकृतिकाशुभाः तत्र स्नानं प्रकुर्वीत अहोरात्रोषितो नरः मोदते दक्षिणे शृङ्गे महामेरो शिलोच्चये अथात्र मुञ्चते प्राणान् कृत्वा कर्म सुदुष्करम् मेरुशृङ्गं परित्यज्य मम लोकं प्रपद्यते दक्षिणे पश्चिमे भागे मन्दारस्य यशस्विनी अत्र धारा पतत्येका आदित्य समतेजसा तत्र स्नानं प्रकुर्वीत अहोरात्रोषितो नरः मोदते पश्चिमे भागे ध्रुवो यत्र प्रवर्तते अथात्र मुञ्चते प्राणान् मम कर्म व्यवस्थितः सर्वपाप विनिर्मुक्तो मम लोके च मोदते तस्य पश्चिम पार्श्वे तु गुह्यं देव समन्वितम् चक्रावर्तमिति ख्यातम् अगाधश्च महाह्रदः स्नानं करोति यस्तत्र पञ्चभक्तोषितो नरः मोदते मेरुशृङ्गेषु स्वच्छन्दगमनालयः अथ वै मुञ्चते प्राणान् चक्रवर्ती महायशाः शृङ्गान् सर्वान् परित्यज्य मोदते मम सन्निधौ देशं वायव्यमाश्रित्य तस्मिन् विन्ध्यशिलोच्चये तिस्रो धारा पतन्ति यत्र मुसलाकृतयः शुभाः तत्र स्नानं प्रकुर्वीत मम चित्तव्यवस्थितः मोदते सर्वशृङ्गेषु चैकचित्तं समाश्रितः अथात्र मुञ्चते प्राणान् तस्मिन् गुह्ये यशस्विनी सर्वसङ्गं परित्यज्य मम लोकं स गच्छति तस्य विक्रोशमात्रेण दक्षिणां दिशमाश्रितः गुह्यो गभीरको नाम अगाधश्च महाह्रदः तत्र स्नानं प्रकुर्वीत अष्टरात्रोषितो नरः मोदते सर्वद्वीपेषु स्वच्छन्दगमनालयः अथ वै मुञ्चते प्राणान् मम कर्म व्यवस्थितः सर्वद्वीपान् परित्यज्य मम लोकं प्रपद्यते तस्य पश्चिम पार्श्वे तु गुह्यं वै परमं महत् सप्तधारा पतन्त्यत्र अगाधश्च महाह्रदः तत्र स्नानं प्रकुर्वीत अहोरात्रोषितो नरः मोदते शक्रलोके तु स्वच्छन्दगमनालयः अथ वै मुञ्चते प्राणान् स्वकर्म परिनिष्ठितः सर्वसङ्घं परित्यज्य मम लोकं प्रपद्यते क्षेत्रस्य मण्डलं तस्य कथ्यमानं मया शृणु स्यमन्त पञ्चकं चैव मन्दारस्य गिरौ मम तत्र तिष्ठामि शुश्रोणि विन्ध्यस्य गिरिमूर्धनि
मन्दारे परमं गुह्यं तस्मिन् गुह्यशिलोच्चये दक्षिणे संस्थितं चक्रं वामे स्थाने च वै गदा य एतच्छृणोयान्नित्यं गुह्यं मन्दार संस्थितम् लाङ्गले मुसलं चैव शङ्खस्तिष्ठति चाग्रतः तव चैव प्रियार्थाय मम भक्त सुखावहम् एतन्न जानते केचिन् मम माया विमोहिताः मुच्च भागवता श्रुद्धान् ये च वाराहमाश्रिताः इति श्रीवराहपुराणे भगवच्छास्त्रे मन्दार महिमा निरूपणं नाम त्रयश्चत्वारिंशदधिकशततमोऽध्यायः।